राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। Ram Ram Ram. Welcome to all of you for today's class of learning to chant Vishnu Sahasranama. Vihan, श्रूयते वा? आम् सर्। स्क्रीन् अपि दृश्यते किल? आम् सर्। उत्तमम्. Okay. Today what we will do is I guess in the last class we said we will do one more Parayanam and then learn the new shlokas. We will do the reverse of it. We'll learn the new shlokas and then based on the time we will try to do the Parayanam. We'll do quick Dhyana shlokas Parayanam and then we will go to to learn the new shlokas. Based on the time we will do the Parayanam how much ever is possible. We'll do that. Om Shuklambaradharam Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarvavighnopashantaye Narayanam Namaskritya Naram Chaiva Narottamam Devim Saraswatim Vyasam Tato Jayamudirayet Vyasam Vasishthanaptaram Shakteh Pautramakalmasham Parasharatmajam Vande Shukatatantaponidhim Vyasaya Vishnurupaya Vyasarupaya Vishnave Namo Vai Brahmanidhaye Vasisthaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane Sadaika Rupa Rupaya Vishnave Sarvajishnave. विहान अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थैयस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं
कल्पवृक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ओम विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु। ॐ नम इति। भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्. Yes, we had learnt these 4 shlokas in the Phalashruti. We will learn from the 5th shloka now. We had Bhaktiman yasadotthaya भक्तिमान्यः शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान भ महाप्राण भक्तिमान यह सदोत्थाय था इज महाप्राण था सदोत्थाय
यः सदोत्थाय यः सदोत्थाय शुचिस्तद्गतमानसः शुचिस्तद्गत द is there then ga is also there शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् Once again भक्तिमान् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् यशः प्राप्नोति विपुलं यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च ज्ञातिप्राधान्यमेव च ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति अचलां श्रियमाप्नोति अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च धमः प्राण प्राधान्यमेव च अचलां श्रियमाप्नोति प अन्ना इज देयर श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च
यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति वीर्यं तेजश्च विन्दति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् भवत्यरोगो द्युतिमान् भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः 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 न भयं भमः प्रण भयं क्वचिदाप्नोति क्वचित् आप्नोति क्वचिदाप्नोति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति. We should be careful when we are saying tejascha. It is not sa, it is sha. Tejascha vindati. Bhavatya rogo bha mahaprana bhavatya rogo द्युतिमान बल रूप गुणान्वितः नादीर्घ गुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः विद्या
रोगार्थो मुच्यते रोगात् रोगार्तो मुच्यते रोगात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः मुच्येतापन्न आपदः मुच्येतापन्न आपदः रोगार्थो मुच्यते रोगात् बद्धो धामः प्राण बद्धो मुच्येत बन्धनात् धामः प्राण बन्धनात् भयात् भयान् भयान् मुच्येत भामः प्राण भयान् मुच्येत भीतस्तु अगेन भामः प्राण भीतस्तु मुच्येतापन्न आपदः मुच्येतापन्न आपदः the after the visarga in the end. रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितिरत्याशु दुर्गाण्यतितरत्याशु दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् पुरुषः पुरुषोत्तमम् पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः नित्यं भक्तिसमन्वितः नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण there are two nas here स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण नित्यं भक्ति भामः प्राण
भक्ति समन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवाश्रयो मर्त्यः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः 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 सर्वपापविशुद्धात्मा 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 याति ब्रह्म सनातनम् याति ब्रह्म सनातनम् याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा धामः प्रण सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् याति ब्रह्म सनातनम् there ba becomes double there yati brahma sanatanam वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा
याति ब्रह्म सनातनम् न वासुदेव भक्तानां न वासुदेव भक्तानां न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् अशुभं विद्यते क्वचित् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं जन्म मृत्युजरा व्याधि भयं जन्म मृत्युजरा व्याधि भयं नैवोपजायते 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 न वासुदेव भक्तानां भामः प्राण न वासुदेव भक्तानां क and ta भक्तानां अशुभम again भामः प्राण अशुभम विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयम धामः प्राण जन्म मृत्यु जरा व्याधि भयम one single word, that's why it is together. जन्म मृत्यु जरा व्याधि भयम नैवोपजायते भयं नैवोपजायते. So the second line, it is preferred that we tell the full line together. जन्म मृत्यु जरा व्याधि भयं नैवोपजायते, because the vyadhi, that's why we need to split there. Since it is one single word, जन्म मृत्यु जरा व्याधि भयं नैवोपजायते, भयं नैवोपजायते, भयं नैवोपजायते. न वासुदेव भक्तानां अशुभं विद्यते क्वचित्, क्षम्यतां, न वासुदेव भक्तानां अशुभं विद्यते क्वचित् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते जन्म मृत्युजरा व्याधि भयं नैवोपजायते जन्म मृत्युजरा व्याधि भयं नैवोपजायते न वासुदेव भक्तानां अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते. न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तव मधीयानः, विद्या म्यूट मध्ये अस्ति. इमं स्तव मधीयानः इमं स्तव मधीयानः श्रद्धा भक्ति समन्वितः श्रद्धा भक्ति समन्वितः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति
श्रीधृतिस्मृतिकीर्तिभिः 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 इमं स्तवमधीयानः धामः प्राण स्तवमधीयानः श्रद्धा धामः प्राण भक्ति भामः प्राण श्रद्धा भक्ति समन्वितः युज्येतात्म सुख खामः प्राण क्षान्ति श्री धृति धामः प्राण स्मृति कीर्तिभिः भामः प्राणादे कीर्तिभिः. Ideally, again, even in this shloka, second line should be told together. Yujyetatma sukha kshanti shri dhriti smriti kirtibhihi. It is one single word. Imam stava madhiyanah shraddha bhakti samanvitah. इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्म सुख क्षान्ति श्री धृति स्मृति कीर्तिभिः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृति कीर्तिभिः इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यम् न क्रोधो न च मात्सर्यम् न क्रोधो न च मात्सर्यम् न लोभो नाशुभा मतिः न लोभो नाशुभा मतिः न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भवन्ति कृतपुण्यानां भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे भक्तानां पुरुषोत्तमे भक्तानां पुरुषोत्तमे न क्रोधो धमः प्रण न च मात्सर्यं मात्सर्यं न लोभो भामः प्रण अगेन लोभो नाशुभा भादीर्घ एंड महाप्राण नाशुभा मतिः भवन्ति महाप्राण अगेन भवन्ति कृतपुण्यानां भक्तानां भागे महाप्राण पुरुषोत्तमे न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां
भक्तानां पुरुषोत्तमे भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः स चन्द्रार्कनक्षत्रा द्यौः स चन्द्रार्कनक्षत्रा द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महोदधिः खन्दिशो भूर्महो दधिः खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण वासुदेवस्य वीर्येण वासुदेवस्य वीर्येण विधृतानि महात्मनः विधृतानि महात्मनः विधृतानि महात्मनः द्यौः सचन्द्रार्कनक्षत्रा अत्र दीर्घादे सचन्द्रार्कनक्षत्रा खं दिशो खन्दिशो भूः महोदधिः भूर्महोदधिः भा इज महाप्राणा अगेन ध इज महाप्राणा भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः विधृतानि ध महाप्राण महात्मनः द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महोदधिः द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः वासुदेवस्य वीर्येण विधृतानि महात्मनः वासुदेवस्य वीर्येण विधृतानि महात्मनः द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः द्यौः स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः. Let's see all the 10 shlokas that we learned today. Bhaktiman yassadotthaya shuchistadgatamanasah
सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयन्नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः. Okay, people who want to chant these 14 shlokas can raise your hands. 4 shlokas of last class and 10 shlokas of today we can do once, I guess. So let's see if we can do it. You can start raising hands and then I will try calling people's name. Krishnan Yoga Bhishma Uvacha. भीष्मवाचा उवाच इति तं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण परिकीर्तितं Prakirtitam. That is correct. Very good. Next, Ravi Shankar Ranganath. नमांसि महोदय. Namamsi. Ya idam य इदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः. Uttamam. धन्यवादः. Next is Jyoti Mantri. वेदान्तगो ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः
स्यात् शूद्रः सुखमवाप्नुयात् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्. वैश्यो Repeat. The second line repeat. Thank you, sir. वैश्यो धनसमृद्धः स्यात् शूद्रं सुखमवाप्नुयात्. It is Shudraha. Shudra Sukhamavapnuyat. Okay, धन्यवादः. okay, No okay, problem. धन्यवाद. धन्यवादः. जयश्री रुद्रपट्न. धर्मार्थी प्राप्नुया धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी कामी प्रजायार्थी. Jyoti Bhagini, please mute yourself. धर्मार्थी प्राप्नुया धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्. In the second line, it is Kamana Vapnuyat. It is not Kaman Vapnuyat. Kamana, this is na full letter. Kamana Vapnuyat Kami. Otherwise, everything was right. Perfect. कामान वाप्नुयात् कामी. Correct. Next धन्यवाद. is Sri Lata. Bhaktiman. Sri Lata Bhagini. You have to unmute yourself. Sri Lata, you are muted. Okay, we'll come back later. Monisha Naresh. नमस्ते भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्. Uttama. Please go on mute. Next is Bharanishwari. Yashah prapnoti. यशस् प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्तमम्. In the first line, there is no yashas. It is yashah prapnoti. Yashah prapnoti. Correct. When you join that with pa, yashah prapnoti. Pa, yashah prapnoti. Similarly, shreyah prapnoti. You can say shreyah prapnoti. Shreyah prapnoti. Shreyah prapnoti uttamam. यशस् प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्य उत्तमम्. श्रेयः प्राप्नोत्यनुत्तमम्. श्रेयः प्राप्नोत्य उत्तमम्. धन्यवादः. भुवनेश्वरी. न भयं क्वचिदाप्नोति. Sir, can I? Who is this? It's Sri Lata. Please go ahead. Okay. Na bhayam kvachidapnoti वीर्यं तेजश्च विन्दति भवत्य रोगो द्युतिमान् बलरूपगुणान्वितः. Uttamam. Very good. धन्यवाद. Next is, I guess, Bhuvaneshwari. रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः. In all the places, the Mahaprana needs to be stressed. Baddho, bandhanat, bhayat,
Bhitastu in all the places. When you are practicing, practice with Mahaprana. Uttamam. ओके जी धन्यवादः Next is Padmakshi. Durganyatitiratyashu दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः. Uttama. Next is Neha. Vasudevashrayo वासुदेवाश्रोयमर्त्यः वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्. Uttama. Shobha Latamani. Navasudeva न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते. Also practice if you can say Ashubham Vidyate Navasudeva Bhaktanam Ashubham Vidyate Kvachit. Similarly, Vyadhi Bhayannai Okay, we can continue, Mahodaya. Navasudeva Bhaktanam with Ashubham Vidyate Kvachit is in one pada only. Okay, So okay, hence it okay. is together. Navasudeva Bhaktanam Ashubham शुभं Vidyate विद्यते Kvachit. क्वचित् Correct. जन्म मृत्यु जरा व्याधि भयं नैवोपजायते. Okay, Next is धन्यवादः. Geeta Advani. Please go on mute. Geeta Advani. Imam Stavamadhiyanah. Geeta Advani, please, you can unmute yourself and chant. Not able to hear you. Okay, maybe not happening. Ramachandran V. Imam stavamadiyanah Shraddha Bhakti Samanvitaha Yujyetatma Sukha Kshanti Shri Dhriti Smriti Kirti Bhihi. Uttamam. Chaya Vaidya. Nakrodho. न क्रोधो न च मात्सर्यन् न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे. Uttamam. Mukund Srihari. Dyausa Chandrarka. द्यौस चंद्रार्क नक्षत्र खं दिशो भूमहो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः. It is Khandisho, Khandisho, Bhuhu Mahodadihi. When you join and say it is Bhur Mahodadihi. Rakar, Refa is there. Khandisho Bhur Mahodadihi. खं दिशो भूर्महो दधिः. Okay, we will stop our class for today here. Missed the last 2-3 classes and I'm seeing the questions, could not find the recordings of those sessions in my course page. Kindly let me know if it will be uploaded. Okay, in the last few, except for the last class, we did only the chanting. Maybe that's the reason it was not there. Last class should be uploaded. So you should get that. If it is not, I will ask them to upload. Okay, I guess those were the questions. Hopefully next week we will continue learning the new shlokas, and then we are coming closer to the learning with the shlokas. I guess we have maybe about 30 or 40 more shlokas all put together. So about 3 or 4 classes, and then we will do the chanting of all the shlokas, and then we will take it forward from there.
I am assuming that all of you are practicing very well all the shlokas, the Vishnu Sahasranama. Maybe once we complete the learning all the shlokas, maybe after about 2-3 weeks, we'll also have, I don't say, yeah, maybe it could be a test kind of how well you have learned. Maybe if somebody have, some people of some of you have, if you have memorized, we can check the memorization, or if you are able to read Parayanam, if you are able to do the Parayanam test, we will do at the end of the class. So I would request all of you to start practicing. If there are any doubts, we can clarify those doubts during our upcoming classes. With that, we'll stop our class for today. Sarve bhavantu sukhinah, sarve santu niramayaah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet, काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी, देशोऽयं क्षोभरहितः, ब्राह्मणाः सन्तु निर्भयाः, स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः, गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु. Ram Ram Ram. We'll meet in the next class.